वर्णं चतुर्भुजं प्रसन्नवदनं ध्याये सर्वविघ्नोपशान्तये। अग्निमीहेले पुरोहितं यज्ञस्य देवभृत्विजम् होता आरं रत्नधातामम् इषेत्वोर्जेत्वा आवायवस्था देवो वस्सविता प्राग्पायतु श्रेष्ठतमाय कर्मणे अग्नाया आहि वीतगे गृणानो हव्यता आदगे निहोता आसत्सि बर्हिषि सन्नो देवीरभिष्टाय आपो भवन्तु पीतगे संयोरभिश्रावन्तु नः सप्तास्य आसन् परिधयस्त्रिः सप्त समिध कृताः देवायत्यज्ञम् तन्वाना अभद्रम् पुरुषम् पशुम् यज्ञेन यज्ञमायजन्त देवास्तानि धर्माणि प्रथमान्यासन् देहनाकम् महिमानः सजन्त यत्र पूर्वे साध्याः सन्ति देवाः तद्विष्णा अपरमं पदज्ञसदा पश्यन्ति सूरयाः दिवि एव चक्षुरातातम् तद्विप्रासो विपन्यवो जागृवाग्।